न्यासदशकं तुलि एकादशी प्रत्येकं श्रीमान् वेङ्कटनाधार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि अहं मद्रक्षणभरो मद्रक्षणफलं तथा न मम श्रीपतेरेवेत्यात्मानं निक्षिपेद्बुधः न्यस्याम्य किञ्चनः श्रीमन्ननुकूलोऽन्यवर्जितः विश्वासप्रार्थना पूर्वम् आत्मरक्षाभरं त्वयि स्वामी स्वशेषं स्ववसं स्वभरत्वेन निर्भरम् स्वदत्तस्वधिया स्वार्थं स्वस्मिन् यस्यति मां स्वयम् श्रीमन् अभीष्टवरद शरणं गतः एतद्देहावसाने वा त्वत्पादं प्रापयस्वयं त्वच्छे षत्वे स्थिरधियं त्वत्प्राप्यैकप्रयोजनम् निषिद्धकाम्यरहितं कुरु मां नित्यकिङ्करम् देवी भूषणहेत्यादिजुष्टस्य भगवं स्थवा ु कैङ्कर्येषु नियुङ्क्ष्व माम् मां मदीयं च निखिलं चेतनाचेतनात्मकम् स्वकैङ्कर्योपकरणं वरदस्वीकुरु स्वयम् त्वदेकरक्षस्य ममत्वमेव करुणाकरा य पापानि प्रवृत्तानि निवर्तय अकृत्यानां च करणं कृत्यानां वर्जनं च मे क्षमस्वनिखिलं देवा प्रणतार्तिहरप्रभो श्रीमान् नियतपञ्चाङ्गं मद्रक्षणभरार्पणम् चीकरत् स्वयं स्वस्मिन्नतोऽहमिह निर्भरः संसारावर्तवेगप्रशमनस्सुभद्रुग्देशिकप्रेक्षितोऽहम् सत्यक्तोन्यैरुपायैरनुचितचरिते स्वद्यसन्ताभिसन्धिः निशङ्कस्तत्त्वदृष्ट्वा निरवधिकदयं प्राप्य संरक्षकं त्वाम्यस्य त्वत्पादपद्मे वरद निजभरं निर्भरो निर्भयोऽस्मि इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु ज्ञासदशकम्